ॐ सुमुखश्चैव दन्तश्च कपिलो गजकर्णक अमङ्गोदरश्च विकटो विघ्ननाशो विनायक ॐ लकेतुर्गणाधिक्षो भारचन्द्रो गजाननः पादशैस्तानि नामानि यः पठे शृणुयादपि विद्या सङ्कटेश्चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरणम् देवम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये अभिप्सिद्धरथसिद्ध्यार्थम् पूजितो यस्तुरासुरैः सर्वविघ्नातरे तस्मै श्रीमन्महागणाधिपतये नमः ईश्वरदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः मातापिता चरणकमलेभ्यो नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः शचीपुरन्दराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः देवेभ्यो गुरवेभ्यो नमः देवेभ्यो आचार्येभ्यो नमः देवेभ्यो ब्राह्मणेभ्यो नमः देवेभ्यो सर्वेभ्यो नमो नमः विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव शुभकार्येषु सर्वदा गङ्गणपतये नमः गजानन्द महाराज की जय आद्यावाहित महागणपतये नमः शुद्धस्नानं समर्पयामि महागणपतये नमः